मधुसूदन सरस्वती विरचितायां श्रीमद्भगवद्गीता गूढार्थदीपिकायां प्रथमोऽध्यायः। धृतराष्ट्र उवाच। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। तत्र अशोचानन्वशोचस्त्वम् इत्यादिना शोकमोहादि सर्वासुरपाप्मनिवृत्ति उपायोपदेशेन स्वधर्म अनुष्ठानात् पुरुषार्थः प्राप्यताम् इति भगवदुपदेशः सर्वसाधारणः। भगवद् अर्जुन संवादरूपा च आख्यायिका विद्यास्तुत्यर्थजनकयाज्ञवल्क्य संवादादिवद् उपनिषत्सु। कथं प्रसिद्धमहानुभावोऽपि अर्जुनो राज्यगुरुपुत्रमित्रादिषु अहम् एषां मम एत इत्येवं प्रत्ययनिमित्तस्नेहनिमित्ताभ्यां शोकमोहाभ्याम् अभिभूत विवेकविज्ञानः स्वत एव क्षत्रधर्मे युद्धे प्रवृत्तः अपि तस्माद्युद्धाद् उपरराम। परधर्मं च भिक्षाजीवनादि क्षत्रियं प्रतिनिषिद्धं कर्तुं प्रववृते। तथा च महत्यनर्थे मग्नोऽभूत् भगवत् उपदेशाच्च इमां विद्यां लब्ध्वा शोकमोह अवपनीय पुनः स्वधर्मे प्रवृत्तः कृतकृत्यो बभूव इति प्रशस्ततरेयं महाप्रयोजना विद्येति स्तूयते। अर्जुनापदेशेन च उपदेशाधिकारी दर्शितः तथा च व्याख्यास्यते। स्वधर्मप्रवृत्तौ जातायाम् अपि तत्प्रच्युतिहेतुभूतौ शोकमोहो कथं भीष्मम् अहं संख्ये इत्यादिना अर्जुनेन दर्शितौ। अर्जुनस्य युद्धाख्ये स्वधर्मे विनापि विवेकं किं निमित्ता प्रकृतिः इति दृष्ट्वा तु पाण्डवानीकम् इत्यादिना परसैन्यचेष्टितं तन्निमित्तम् उक्तम्। तद् उपोद्घातत्वेन धृतराष्ट्रप्रश्नः सञ्जयं प्रति धर्मक्षेत्रे इत्यादिना श्लोकेन। तत्र धृतराष्ट्र उवाच इति वैशम्पायनवाक्यं जनमेजयं प्रति। पाण्डवानां जयकारणं बहुविधं पूर्वम् आकर्ण्य स्वपुत्रराज्यभ्रंशाद्भीतो धृतराष्ट्रः पप्रच्छ स्वपुत्रजयकारणम् आशंसन्। पूर्वं युयुत्सवो योद्धुम् इच्छुवः अपि सन्तः कुरुक्षेत्रे समवेताः सङ्गताः मामका मदीया दुर्योधनादयः पाण्डवाश्च युधिष्ठिरादयः किम् अकुर्वत किं कृतवन्तः। किं पूर्वोद्भूत युयुत्सानुसारेण युद्धम् एव कृतवन्त उत केनचिन्निमित्तेन युयुत्सानिवृत्त्यान्यदेव किञ्चित् कृतवन्तः। भीष्मार्जुनादि वीरपुरुषनिमित्तं दृष्टभयं युयुत्सानिवृत्तिकारणं प्रसिद्धम् एव अदृष्टभयम् अपि दर्शयितुम् आह धर्मक्षेत्र इति। धर्मस्य पूर्वम् अविद्यमानस्य उत्पत्तेर्विद्यमानस्य च वृद्धेर्निमित्तं सस्यस्यैव क्षेत्रं यत् कुरुक्षेत्रं सर्वश्रुतिस्मृतिप्रसिद्धम्। बृहस्पतिरुवाच याज्ञवल्क्यं यदनु कुरुक्षेत्रं देवानां देवयजनं सर्वेषां भूतानां ब्रह्मसदनम् इति जाबालश्रुते। हे कुरुक्षेत्रं वै देवयजनम् इति शतपथश्रुतेश्च। तस्मिन् गताः पाण्डवाः पूर्वमेव धार्मिकाः यदि पक्षद्वय हिंसानिमित्ताद् अधर्माद् गीताद्
निवर्तेरंस्ततः प्राप्तराज्या एव मत्पुत्राः अथवा धर्मक्षेत्रमाहात्म्येन पापानाम् अपि मत्पुत्राणां कदाचित् चित्तप्रसादः स्यात् तदा च ते अनुतप्ताः प्राक् कपटोपात्तं राज्यं पाण्डवेभ्यो यदि दद्युः तर्हि विनापि युद्धम् हता एवेति स्वपुत्रराज्यलाभे पाण्डवराज्यलाभे च दृढतरम् उपायम् अपश्यतो महानुद्वेग एव प्रश्नबीजम्। संजय इति च सम्बोधनं रागद्वेषादिदोषान् सम्यग् जितवान् असि इति कृत्वा निर्व्याजम् एव कथनीयं त्वयेति सूचनार्थम्। मामकाः किमकुर्वत इति एतावतैव प्रश्ननिवहि पाण्डवाश्चेति पृथङ् निर्देशन् पाण्डवेषु ममकाराभावप्रदर्शनेन तद्द्रोहम् अभिव्यनक्ति। संजय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढम् दुर्योधनस्तदा आचार्यम् उपसंगम्य राजा वचनमब्रवीत्। एवं कृपालोकव्यवहारनेत्राभ्यामपि हीनतया महतः अन्धस्य पुत्रस्नेहमात्राभिनिविष्टस्य धृतराष्ट्रस्य प्रश्ने विदित अभिप्रायस्य संजयस्य अतिधार्मिकस्य प्रतिवचनम् अवतारयति वैशम्पायनः। तत्र पाण्डवानां दृष्टभयसम्भावनापि नास्ति। अदृष्टभयं तु भ्रान्त्यार्जुनस्य उत्पन्नं भगवतोपशमितमिति पाण्डवानाम् उत्कर्षस्तु शब्देन द्योत्यते। स्वपुत्रकृतराज्यप्रत्यर्पणशङ्कया तु माग्लासीरिति राजानं तोषयितुं दुर्योधनदौष्ट्यम् एव प्रथमतो वर्णयति दृष्ट्वे इति। पाण्डुसुतानाम् अनेकं सैन्यं व्यूढं व्यूहरचनया धृष्टद्युम्नादिभिः स्थापितं दृष्ट्वा च अक्षुजानेन विषयीकृत्य तदा सङ्ग्रमोद्यमकाले आचार्यं द्रोणनामानं धनुर्विद्यासम्प्रदायप्रवर्तयितारम् उपसंगम्य स्वयम् एव तत्समीपं गत्वा न तु स्वसमीपम् आहूय एतेन पाण्डवसैन्यदर्शनजनितं भयं सूच्यते। भयेन स्वरक्षार्थं तत्समीपगमने अपि आचार्यगौरवव्याजेन भयसंगोपनं राजनीतिकुशलत्वादित्याह राजेति। आचार्यं दुर्योधनः अब्रवीत् इति एतावत् एव निर्वाहे वचनपदं संक्षिप्त बह्वर्तत्वादि बहुगुणविशिष्टे वाक्यविशेषे संक्रमितुं वचनमात्रम् एव अब्रवीत् न तु कञ्चिद् अर्थम् इति वा। पश्यैतां पाण्डुपुत्राणाम् आचार्यं महतीं चमूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। तदेव वाक्यविशेषरूपं वचनम् उदाहरति। पश्यैताम् इति इत्यादिना तस्य संजनयन् हर्षम् इति अतः प्राक्तनेन पाण्डवेषु प्रियशिष्येषु अतिस्निग्धहृदयत्वाद् आचार्यो युद्धं न करिष्यति इति सम्भाव्य तस्मिन् परेषाम् अवज्ञां विज्ञापयन् तस्य क्रोधातिशयम् उत्पादयितुम् आह। एताम् अत्यासन्नत्वेन भवद्विधानपि महानुभावान् अवगणय्य भयशून्यत्वेन स्थितां पाण्डुपुत्राणां चमूं महतीम् अनेक अक्षौहिणी सहितत्वेन दुर्निवारां पश्य अपरोक्षीकुरु। प्रार्थनायां लोट्। अहं शिष्यत्वात् त्वां
आचार्यं प्रार्थय इत्याह आचार्येति। दृष्ट्वा च तत्कृताम् अवज्ञां स्वयम् एव ज्ञास्यसीत् इति भावः। ननु तदीयावज्ञा सोढव्यैवास्माभिः प्रतिकर्तुं शक्यत्वादित्याशङ्क्य तन्निरसनं तव सुकरम् एव इति आह। व्यूढां तव शिष्येण इति। शिष्यापेक्षया गुरोराधिक्यं सर्वसिद्धम् एव। व्यूढां तु दृष्टद्युम्नेन इति अनुक्त्वा द्रुपदपुत्रेण इति कथनं द्रुपदपूर्ववैरसूचनेन क्रोधोद्दीपनार्थम्। धीमतेति पदम् अनुपेक्षणीयत्वसूचनार्थम्। व्यासङ्गान्तरनिराकरणेन त्वरातिशयार्थं पश्य इति प्रार्थनम्। अन्यच्च हे पाण्डुपुत्राणाम् आचार्य न तु मम तेषु स्नेहातिशयात् द्रुपदपुत्रेण तव शिष्येण इति त्वद्वदार्थम् उत्पन्नः अपि त्वयाध्यापित इति तव मौढ्यम् एव मम अनर्थकारणम् इति सूचयति। शत्रोः तव सकाशात्त्वद्वधोपायभूता विद्या गृहीत इति तस्य धीमत्वम्। अतएव तच्चमूदर्शनेन आनन्दस्तवैव भविष्यति भ्रान्तत्वान्न अन्यस्य कस्यचित् अपि। यं प्रति यं प्रदर्शनीयेति त्वमेवैतां पश्येति आचार्यं प्रति तत्सैन्यं प्रदर्शयन् निगूढं द्वेषं द्योतयति। एवञ्च यस्य धर्मक्षेत्रं प्राप्य आचार्ये अपि ईदृशी दृष्टबुद्धिस्तस्य का अनुतापशङ्का सर्वाभिशङ्कित्वेन अतिदुष्टाशयत्वात् इति भावः। अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः। ननु एकेन द्रुपदपुत्रेण अप्रसिद्धेन अधिष्ठितां चमूम् एताम् अस्मदीयो यः कश्चिदपि जेष्यति किमिति त्वमुत्तामि असीत्यत आह। अत्र शूरा इत्यादिभिः त्रिभिः न केवलमत्र धृष्टद्युम्न एव शूरो येनोपेक्षणीयता स्यात् किन्त्वस्यां चम्वामन्येऽपि बहवः शूरा सन्ति इति अवश्यम् एव तज्जये यतनीयम् इति अभिप्रायः। शूरान् एव विशिनष्टि महेश्वासा इति। महान्तः अन्यैः प्रदृश्या इश्वासा धनुषीयेषा ते तथा। दूरत एव परसैन्यविद्रावणकुशला इति भावः। महाधनुरादिमत्वेऽपि युद्धकौशलाभावम् आशङ्क्याः युधि युद्धे भीमार्जुनाभ्यां सर्वसम्पत्तिन्न पराक्रमाभ्यां समास्तुल्यः। तानेवाह युयुधान इत्यादिना महारथा इत्यन्तेन। युयुधानः सात्यकिः द्रुपदश्च महारथः इत्येकः। अथवा युयुधान विराट द्रुपदानां विशेषणं महारथ इति। दृष्टकेतु चेकितान काशीराजानां विशेषणं वीर्यवान् इति। पुरुजित् कुन्तिभोज शैब्यानां विशेषणं नरपुङ्गव इति। विक्रान्तो युधामन्युः वीर्यवांश्च उत्तमौजा इति द्वौ। अथवा सर्वाणि विशेषणानि समुच्चित्य सर्वत्र योजनीयानि। सभद्रोऽभिमन्युः द्रौपदेयाश्च द्रौपदीपुत्राः प्रतिविश्वादयः पञ्चाचकारादन्येऽपि पाण्ड्यराजघटोत्कच प्रभृतयः। पञ्चपाण्डवास्त्वतिप्रसिद्धा एवेति न गणिताः। ये गणिताः सप्तदशान्येऽपि तदीयाः सर्व एव महारथाः। सर्वे अपि महारथा एव नैकोऽपि रथोः अर्धरथो वा। महारथा
इत्यतिरथत्वस्य अपि उपलक्षणम् तल्लक्षणं च 11,000 योधयेद्यस्तु धन्विनाम् शस्त्रशास्त्रप्रवीणस्य महारथ इति स्मृतः अमितान्योधयेद्यस्तु सम्प्रोक्तः अतिरथस्युत्सः रथस्त्वेकेन यो योद्धा तन्नयूनोर्धरतः स्मृतः इति दृष्टकेतुश्चेकिनानः काशिराजश्च वीर्यवान् पुरुजित्कौन्तिभोजश्च शैब्यश्च नरपुङ्गवः नन्वेकेन द्रुपदपुत्रेण अप्रसिद्धेन अधिष्ठितां चमूम् एताम् अस्मदीयो यः कश्चिदपि जेष्यति किमिति त्वमुत्ताम्यसीत्यत आह अत्र शूरा इत्यादिभिः स्त्रिभिः न केवलम् अत्र दृष्टद्युम्न एव शूरो येन उपेक्षणीयता स्यात् किंस्त्वया चम्वामन्येऽपि बहवः शूरा सन्ति इति अवश्यम् एव तज्जये यतनीयम् इति अभिप्रायः शूरानेव विशिनष्टि महेश्वासा इति महान्तः अन्यैः प्रदृश्या इश्वासा धनुषि येषा ते तथा दूरत एव परसैन्यविद्रावणकुशला इति भावः महाधनुरादिमत्वेऽपि युद्धकौशलाभावम् आशङ्क्याः युधि युद्धे भीमार्जुनाभ्यां सर्वसम्पत्तिन्न पराक्रमाभ्यां समास्तुल्याः तानेवाह युयुधान इत्यादिनाम महारथा इत्यन्तेन युयुधानः सात्यकिः द्रुपदश्च महारथ इत्येकः अथवा युयुधान विराट द्रुपदानां विशेषणं महारथ इति दृष्टकेतु चेकितान काशिराजानां विशेषणं वीर्यवान् इति पुरुजित्कुन्तिभोज शैब्यानां विशेषणं नरपुङ्गव इति विक्रान्तो युधामन्युः वीर्यवांश्च उत्तमौ च इति द्वौ अथवा सर्वाणि विशेषणानि समुच्चित्य सर्वत्र योजनीयानि सौभद्रः अभिमन्युः द्रौपदेयाश्च द्रौपदीपुत्राः प्रतिविंश्वादयः पञ्चाचकारादन्येऽपि पाण्ड्यराजघटोत्कचप्रभृतयः पञ्चपाण्डवास्त्वतिप्रसिद्धा एवेति न गणिताः ये गणिताः सप्तदशान्येऽपि तदीयाः सर्व एव महारथाः सर्वेऽपि महारथा एव नैकोऽपि रथोऽर्थरथो अर्धरथो वा महारथा इति अतिरथत्वस्य अपि उपलक्षणम् तल्लक्षणं च 11,000 योधयेद्यस्तु धन्विनाम् शस्त्रशास्त्रप्रवीणस्य महारथ इति स्मृतः अमितानि योधयेद्यस्तु सम्प्रोक्तः अतिरथस्तु सः रथस्त्वेकेन यो योद्धा तन्नयूनोर्धरतः स्मृतः इति युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः नन्वेकेन द्रुपदपुत्रेण प्रसिद्धेन अधिष्ठितां चमूम् एताम् अस्मदीयो यः कश्चिदपि जेष्यति किमिति त्वमुत्ताम्यसीत्यत आह अत्र शूराशु इत्यादिभिः स्त्रिभिः न केवलमत्र दृष्टद्युम्न एव शूरो येनोपेक्षणीयता स्यात् किन्त्वस्यां चम्वाम् अन्येऽपि बहवः शूरा सन्ति इति अवश्यम् एव तज्जये यतनीयम् इति अभिप्रायः शूरानेव विशिनष्टि महेश्वासा इति महान्तः अन्यैः प्रदृश्या इश्वासा धनुषि येषा ते तथा दूरत एव परसैन्यविद्रावणकुशला इति भावः महाधनुरादिमत्वेऽपि युद्धकौशलभावम् आशङ्क्याः युधि युद्धे भीमार्जुनाभ्यां सर्वसम्प्रतिन्न पराक्रमाभ्यां समास्तुल्याः तानेवाह युयुधान इत्यादीनां महारथाः इत्यन्तेन युयुधानः सात्यकिः द्रुपदश्च महारथ इत्येकः अथवा युयुधान विराट द्रुपदानां विशेषणं महारथ इति
दृष्टकेतु चेकितानकाशिराजानां विशेषणं वीर्यवान् इति, पुरुजित्कुन्तिभोजशैब्यानां विशेषणं नरपुङ्गव इति, विक्रान्तो युधामन्युः वीर्यवांश्च उत्तमौज इति द्वौ, अथवा सर्वाणि विशेषणानि समुच्चित्य सर्वत्र योजनीयानि। सौभद्रोऽभिमन्युः, द्रौपदेयाश्च द्रौपदीपुत्राः प्रतिविन्ध्यादयः पञ्चाचकारादन्येऽपि पाण्ड्यराजघटोत्कचप्रभृतयः, पञ्चपाण्डवास्त्वतिप्रसिद्धा एवेति न गणिताः। ये गणिताः सप्तदशान्येऽपि तदीयाः सर्व एव महारथाः, सर्वेऽपि महारथा एव, नैकोऽपि रथोऽर्थ अर्धरथो वा। महारथा इति अतिरथत्वस्य अपि उपलक्षणम्, तल्लक्षणं च एको दशसहस्राणि योधयेद्यस्तु धन्विनाम्, शस्त्रशास्त्रप्रवीणश्च महारथ इति स्मृतः। अमितानि योधयेद्यस्तु सम्प्रोक्तः अतिरथस्तु सः, रथस्त्वेकेन यो योद्धा तन्न यूनोर्धरतः स्मृत इति। अस्माकं तु विशिष्टाये तान्निबोध द्विजोत्तम, नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। यद्येवं परबलमितप्रभूतं दृष्ट्वा भीतः असि हन्त, तर्हि सन्धिरेव परैरिष्यतां किं विग्रह अग्रहेणेति आचार्यभिप्रायम् आशङ्क्य आह। तु शब्देन अन्तरुत्पन्नम् अपि भयं तिरोद्धानो दृष्टताम् आत्मनो द्योतयति। अस्माकं सर्वेषां मध्ये ये विशिष्टाः सर्वेभ्यः समुत्कर्षजुषस्तान् मयोच्यमानान्निबोध निश्चयेन मद्वचनाद् अवधारय इति भौवादिकस्य परस्मैपदिनो बुधेरूपम्। ये च मम सैन्यस्य नायका मुख्या न इतारस्तान् असंज्ञार्थम्, असङ्ख्येषु तेषु मध्ये कतिचिन्नामभिर्गृहीत्वा परिशिष्टानु उपलक्ष्येतुं ते तुभ्यं ब्रवीमि, न त्वाजतं किञ्चिदपि तव जापयाम् इति। द्विजोत्तम इति विशेषणेन आचार्यं स्तुवन् स्वकार्ये तदाभिमुख्यं सम्पादयति। दौष्ट्यपक्षे द्विजोत्तम इति ब्राह्मणत्वात् तावद् युद्धाकुशलस्त्वं, तेन त्वयि विमुखे अपि भीष्मप्रभृतीनां क्षत्रियप्रवराणां सत्त्वान्नास्माकं महती क्षतिः इति अर्थः। संज्ञार्थम् इति प्रियशिष्याणां पाण्डवानां चमूं दृष्ट्वा हर्षेण व्याकुलं मनसस्तव स्वीयवीरविस्मृतिर्माभूत् इति मम इयम् उक्तिः इति भावः। तत्र विशिष्टान् गणयति। भवान् द्रोणः, भीष्मः, कर्णः, कृपश्च। समितिं संग्रामं जयति इति समितिञ्जय इति कृपविशेषणं कर्णाद् अनन्तरं गण्यं मानत्वेन तस्य कोपम् आशङ्क्य तन्निरासार्थम्। एते चत्वारः सर्वतो विशिष्टाः। नायकान् गणयति। अश्वत्थामा द्रोणपुत्रः। भीष्म आचार्यस्य प्रथमगणनवद् विकर्णादि अपेक्षया तत्पुत्रस्य प्रथमगणनामाचार्यपरितोषार्थम्। विकर्णः स्वभ्राता कनीयान्। सौमदत्तिः सोमदत्तस्य पुत्रः, श्रेष्ठत्वाद् भूरिश्रवाः। जयद्रथः सिन्धुराजः। सिन्धुराजस्तथैव च इति क्वचित् पाठः। किम् एतावन्त एव नायका न इति आह। अन्ये च शल्यकृतवर्मप्रभृतयो मदर्थे मत्प्रयोजनाय जीवितम् अपि त्यक्तुम् अध्यवसिता इति अर्थेन त्यक्तजीविता इति अनेन स्वस्मिन् अनुरागातिशयस्तेषां कथ्यते। एवं स्वसैन्यबाहुल्यं तस्य स्वस्मिन् भक्तिः शौर्यं युद्ध उद्योगो युद्धकौशलं च दर्शितं शूरा इत्यादि विशेषणैः।
भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च। अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। राजा पुनरपि सैन्यद्वय साम्यम् आशंक्य स्वसैन्याधिक्यम् आवेदयति। अपर्याप्तम् अनन्तम् 11 औक्षौहिणी परिमितं भीष्मेण च प्रथितं महिम्ना सूक्ष्मबुद्धिनावितः सर्वतो रक्षितं तत्तादृशगुणवत् पुरुषाधिष्ठितम् अस्माकं बलम्। एतेषां पाण्डवानां बलं तु पर्याप्तं परिमितं 7 अक्षौहिणी मात्रात्मकं त्वन्नानयूनं भीमेन च अतिचपलबुद्धिना रक्षितं तस्माद् अस्माकम् एव विजयो भविष्यति इति अभिप्रायः। अथवा तत् पाण्डवानां बलम् अपर्याप्तं न अलम् अस्माक भस्मभ्यम् कीदृशं तत्। भीष्मः अभिरक्षितः अस्माभिः यस्मै यन्निवृत्त्यर्थम् इति अर्थः। तत् पाण्डवबलं भीष्माभिरक्षितम् इदं पुनरस्मदीयं बलम् एतेषां पाण्डवानां पर्याप्तं परिभवे समर्थं भीमः अतिदुर्बलहृदयः अभिरक्षितो यस्मै तदस्माकं बलं भीमाभिरक्षितं यस्माद् भीमोऽत्ययोग्य एवैतन्निवृत्त्यर्थं तैः रक्षितः तस्माद् अस्माकं न किञ्चिदपि भयकारणम् अस्ति इति अभिप्रायः। एवञ्च यन्निर्भयोऽसि तर्हि किम् इति बहु जल्पसि इति अत आह कर्तव्यविशेषद्योति तु शब्दः। अयनेषु च सर्वेषु यथा भागम् अवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। समरसभारम्भसमये योधानां यथा प्रधानं युद्धभूमौ पूर्वापरादि दिग्विभागेन अवस्थितिस्थानानि यानि नियम्यन्ते तानि अत्र अयनानि उच्यन्ते। सेनापतिश्च सर्वसैन्यम् अधिष्ठाय मध्ये तिष्ठति। तत्र एव वसति यथाभागं विभक्तां स्वां स्वां रणभूमिं अपरित्यज्य अवस्थिताः सन्तो भवन्तः सर्वे अपि युद्ध अभिनिवेशात् पुरतः पृष्ठतः पार्श्वतः च अनिरीक्ष्यमाणं भीष्मं सेनापतिम् एव रक्षन्तु। भीष्मे हि सेनापतौ रक्षिते तत्प्रसादाद् एव सर्वं सुरक्षितं भविष्यति इति अभिप्रायः। तस्य संजनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान्। स्तौतु वा निन्दतु वा एतद् अर्थे देहः पतिष्यति एव इति आशयेन तं हर्षयन् एव सिंहनादं विनद्य शङ्खवाद्यं च कारितवान् इति आह। एवं पाण्डवसैन्यदर्शनाद् अतिभिस्तस्य भयनिवृत्त्यर्थम् आचार्यं कपटेन शरणं गतस्य इदानीम् अपि अयं मां प्रतारयति इति असन्तोषवद् आचार्येण वाङ्मात्रेण अपि अनादृतस्य आचार्योपेक्षा बुद्ध्वा अयनेषु इत्यादिना भीष्म एव स्तुवत्स्तस्य राजो भयनिवर्तकम् हर्षं बुद्धिगतम् उल्लासविशेषं स्वविजयसूचकं
जनयन् उच्चैः महान्तं सिंहनादं विनद्य कृत्वा यद्वा सिंहनादम् इति न मुलन्तम् अतो रैपोषं पुष्यति इति अवत्तस्यैव धातोः पुनः प्रयोगः। शङ्ख दद्मौ वादितवान्। कुरुवृद्धत्वाद् आचार्य दुर्योधनयोः अभिप्रायपरिजानं पितामहत्वाद् अनुपेक्षणं न तु आचार्यवद् उपेक्षणं प्रतापवत्वाद् उच्चैः सिंहनादपूर्वकशङ्खवादनं परेषां भयोत्पादनाय। अत्र सिंहनादशङ्खवाद्ययोः हर्षजनकत्वेन पूर्वापरकालत्वे अपि अभिचरन्यत् जेतेति जनयन् इति शतावश्यं भावित्वरूपवर्तमानत्वे व्याख्यातव्यः। ततः शङ्खाश्च भैर्यश्च पणवानक गोमुखाः सहसैवाभ्यहन्यन्त स शब्दस्तुमुलोऽभवत्। ततो भीष्मस्य सेनापतेः प्रवृत्त्यनन्तरं पणवा आनका गोमुखाश्च वाद्यविशेषाः सहसा तत्क्षणम् एव अभ्यहन्यन्त वादिताः। कर्मकर्तरि प्रयोगः। स शब्दस्तुमुलो महानासीत् तथापि न पाण्डवानां क्षोभो जात इति अभिप्रायः। ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। अन्येषामपि रथस्थत्वे स्थित एव असाधारण्येन रथोत्कर्षकथनार्थं ततः श्वेतैः हयैः युक्त इत्यादिना रथस्तत्त्वकथनम्। तेन अग्निदत्ते दुष्प्रदृश्ये रथे स्थितौ सर्वथा जेतुम् अशक्यावित्यर्थम्। पाञ्चजन्यो देवदत्तः पौण्ड्रः अनन्तविजयः सुघोषो मणिपुष्पकः च इति शङ्खनामकथनं परसैन्ये स्वनामभिः प्रसिद्धा एतावन्तः शङ्खाः भवत्सैन्ये तु नैकोऽपि स्वनामप्रसिद्धः शङ्खः अस्ति इति परेषाम् उत्कर्षातिशयकथनार्थम्। सर्वेन्द्रियप्रेरकत्वेन सर्वान्तर्यामी सहायः पाण्डवानाम् इति कथयितुं ऋषिकेशपदम्। दिग्विजये सर्वान्याज्ञो जित्वा धनम् आरुतवान् इति सर्वथा एव अयमजेय इति कथयितुं धनञ्जयपदम्। भीष्मं हिडिम्बवदादिरूपं कर्म यस्य तादृशः वृकोदरत्वेन बह्वन्नपाकादति बलिष्ठो भीमसेन इति कथितम्। कुन्तीपुत्र इति कुन्त्या महता तपसा धर्मम् आराध्य लब्धः स्वयं च राजसूययाजित्वेन मुख्यो राजा युधि च अयमेव जयभागित्वेन स्थिरो न त्वेतद्विपक्षाः स्थिरा भविष्यन्ति इति युधिष्ठिरपदेन सूचितम्। नकुलः सुघोषं सहदेवो मणिपुष्पकं दद्मौ इति अनुषज्यते। परमेश्वासः काश्यो महाधनुर्धरः काशिराजः न पराजितः पारिजातहरण बाणयुद्धादिमहासङ्ग्रामेषु एतादृशः सात्यकिः। हे पृथिवीपते धृतराष्ट्र स्थिरो भूत्वा शृण्वित्यभिप्रायः। सुगमं मन्यत्। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक्। स घोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्।
धार्तराष्ट्राणां सैन्ये शङ्कादिध्वनिः अतितुमुलः अपि न पाण्डवानां क्षोभकः अभूत्। पाण्डवानां सैन्ये जातस्तु स शङ्खघोषो धार्तराष्ट्राणां धृतराष्ट्रस्य तव सम्बन्धिनां सर्वेषां भीष्मद्रोणादीनामपि हृदयानि व्यदारयत्। हृदयविदारणतुल्यां व्यथां जनितवान् इत्यर्थः। यतः तुमुलः तीव्रः नभश्च पृथिवीं च प्रतिध्वनिभिः आपूरयन्। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः। ऋषिकेशं तदा वाक्यम् इदम् आह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत। यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे। मध्ये रथस्थापनप्रयोजनम् आह योद्धुकामान् न त्वस्माभिः सह सन्धिकामान् अवस्थितान् न तु भयात् प्रचलितान् एतान् भीष्मद्रोणादीन् यावद् गत्वाहं निरीक्षितुं क्षमः स्याम् तावत् प्रदेशे रथं स्थापयेत्यर्थः। यावदिति कालपरं वा ननु त्वं योद्धा न तु युद्धप्रेक्षकोस्तव किमेषां दर्शनेन इत्येत्राह कैः इति। अस्मिन् रणसमुद्यमे बन्धूनाम् एव परस्परं युद्धोद्योगे मया कैः सह योद्धव्यं मत्कर्तृकयुद्धप्रतियोगिनः कैर्मया सह योद्धव्यं किं कर्तृकयुद्धप्रतियोग्यहमिति च महदिदं कौतुकम् एतज्जानमेव मध्ये रथस्थापनप्रयोजनम् इत्यर्थः। योत्स्यमानानवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः। ननु बन्धव एव एते परस्परं सन्धिं कारयिष्यन्ति इति कुतो युद्धम् इति आशङ्क्य आह। य एते भीष्मद्रोणादयो धार्तराष्ट्रस्य दुर्योधनस्य दुर्बुद्धेः स्वरक्षण उपायम् अजानतः प्रियचिकीर्षवो युद्धे न तु दुर्बुद्ध्यपनयदादौ तान् योत्स्यमानानहम् अवेक्षे उपलभे न तु सन्धिकामान्। अतो युद्धाय तत्प्रतियोग्यवलोकनम् उचितम् एव इति भावः। संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम्। भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति। एवम् अर्जुनेन प्रेरितो भगवान् हिंसारूपं धर्मम् आश्रित्य प्रायशो युद्धान्तं व्यावर्तयिष्यति इति धृतराष्ट्राभिप्रायमानलक्ष्य तन्निराचिकीर्षुः संजयो धृतराष्ट्रं प्रत्युक्तवानित्याह वैशम्पायनः। हे भारत, धृतराष्ट्र भरतवंशमर्यादाम् अनुसन्धायापि द्रोहं परित्यज्य जातीनामिति सम्बोधन अभिप्रायः। गुडाकाया निद्राया ईशेन जितनिद्रतया सर्वत्र सावधानेन अर्जुनेन एवम् उक्तो भगवान् अयम् मद्भृत्योऽपि सारथ्ये मां नियोजयति इति दोषम् आसज्य न अकुप्यत् न वा तं युद्धान्यवर्तयत्
किन्तु सेनयोरुभयोर्मध्ये भीष्मद्रोणप्रमुखतः तयोः प्रमुखे सम्मुखे सर्वेषां महीक्षितां च सम्मुखेः आद्याद्यत्वात् सार्वविभक्तिकस्तसिः चकारेण समासनिविष्टोऽपि प्रमुखतः शब्द आकृष्यते। भीष्मद्रोणयोः पृथक् कीर्तनम् अति प्राधान्यसूचनाया रथोत्तमम् अग्निना दत्तं दिव्यं रथं भगवता स्वयमेव सारथ्येन अधिष्ठिततया च सर्वोत्तमं स्थापयित्वा ऋषिकेशः सर्वेषां निगूढाभिप्रायज्ञो भगवान् अर्जुनस्य शोकमोहावुपस्थिताविति विज्ञाय सोपहासम् अर्जुनम् उवाच। हे पार्थ, पृथायाः स्त्रीस्वभावेन शोकमोहग्रस्ततया तत्सम्बन्धिनस्तवापि तद्वत्ता समुपस्थितेति सूचयन् ऋषिकेशत्वम् आत्मनो दर्शयति। पृथा मम पितुः स्वसा तस्याः पुत्रः असि इति सम्बन्धोल्लेखेन च आश्वासयति। मम सारथ्ये निश्चितो भूत्वा सर्वानपि समवेतान् कुरुन् युत्सून् पश्य निश्शङ्कतया इति दर्शनविधि अभिप्रायः। अहं सारथ्ये अतिसावधानस्त्वं तु साम्प्रतम् एव रथित्वं लक्ष्यसि इति किं तव परसेनादर्शनेत्य अर्जुनस्य धैर्यम् आपादयितुं पश्येत्येतावत्पर्यन्तं भगवतो वाक्यम् अन्यथा रथं सेनयोर्मध्ये स्थापयामासेति एतावन्मात्रं ब्रूयात्। तत्रापश्यत्स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्ततः। तत्र समरसमारम्भार्थं सैन्यदर्शने भगवता अभ्यनुजाते सति सेनयोः उभयोः अपि स्थितान् पार्थः अपश्यत् इति अन्वयः। अथ शब्दस्तथा शब्दपर्यायः। परसेनायां पितॄन् पितृव्यान् भूरिश्रवप्रभृतीन् पितामहान् भीष्मसोमदत्तप्रभृतीन् आचार्यान् द्रोणकृपप्रभृतीन् मातुलान् शल्यशकुनिप्रभृतीन् भ्रातॄन् दुर्योधनप्रभृतीन् पुत्रान् लक्ष्मणप्रभृतीन् पौत्रान् लक्ष्मणादिपुत्रान् सखीन् अश्वत्थाम जयद्रथप्रभृतीन् वयस्यान् श्वशुरान् भार्याणां जनयितॄन् सुहृदो मित्राणि कृतवर्म भगदत्तप्रभृतीन्। सुहृद इत्यनेन यावन्तः कृतोपकारा मातामहादयश्च ते द्रष्टव्याः। एवं स्वसेनायाम् अपि उपलक्षणीयम्। एवं स्थिते महान् अधर्मो हिंसेति विपरीतबुद्ध्या मोहाख्यया शास्त्रविहितत्वेन धर्मत्वम् इति ज्ञानप्रतिबन्धकेन च ममकारनिबन्धनेन चित्तवैकल्येन शोकमोहाख्येन अभिभूतविवेकस्य अर्जुनस्य पूर्वम् आरब्धादियुद्धाख्यात् स्वधर्माद् उपरिरंसा महानर्थ पर्यवसायिनी प्रवृत्तेति दर्शयति। कौन्तेय इति स्त्रीप्रभत्वकीर्तनं पार्थवत्तादात्विकमूढतामपेक्ष्य कर्त्र्या स्वव्यापारेण एव आविष्टः व्याप्तः न तु कृपां केनचिद् व्यापारेण आविष्टः इति स्वतः सिद्धैवास्य कृपेति सूच्यते। एतत् प्रकटीकरणाय परयेति विशेषणम्, अपरयेति वा छेदः। स्वसैन्ये पुरापि कृपाद्भूदेव तस्मिन् समये तु कौरवसैन्ये अपि अपरा कृपा भूदि इति अर्थः। विषीदन् विषादम् उपतापं प्राप्नुवन् अब्रवीद् इति उक्ति विषादयोः समकालतां वदन् सगद्गद कण्ठताश्रुपातादि
विषादकार्यम् उक्तिकाले द्योतयति। श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदम् इदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितम्। तदेव भगवन्तं प्रत्यर्जुनवाक्यम् अवतारयति सञ्जयः। अर्जुन उवाच इत्यादिना एवमुक्त्वार्जुनः सङ्ख्ये इत्यतः प्राक्तनेन ग्रन्थेन तत्र स्वधर्मप्रवृत्तिकारणीभूत तत्त्वज्ञानप्रतिबन्धकः स्वपरदेः आत्मात्मीयाभिभानवतो अनात्मविदः अर्जुनस्य युद्धेन स्वपरदेह विनाशप्रसङ्गदर्शिनः शोको महानासीदिति तल्लिङ्गकथनेन दर्शयति त्रिभिः श्लोकैः। इमं स्वजनमात्मीयं बन्धुवर्गं युद्धेच्छुं युद्धभूमौ च उपस्थितं दृष्ट्वा स्थितस्य मम पश्यतः मम इति अर्थः। अंगानि व्यथन्ते मुखं च परिशुष्यति इति श्रमादिनिमित्तशोकापेक्षया तितिक्षयकथनाय सर्वतोभाववाचि परिशब्दप्रयोगः। सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते। वेपथुः कंपः, रोमहर्षं पुलकितत्वं, गाण्डीवभ्रंशेन अधैर्यलक्षणं दौर्बल्यं, त्वक्परिदाहेन च अन्तःसन्तापो दर्शितः। गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः। अवस्थातुं शरीरं धारयितुं च न शक्नोमि इति अनेन मूर्छा सूच्यते। तत्र हेतुः मम मनो भ्रमति इव एति। भ्रमणकर्तृत्सादृश्यं नाम मनसः कश्चिद् विकारविशेषो मूर्छायाः पूर्वावस्था चौ हेतौ। यत एवम् अतो नावस्थातुं शक्नोमि इति अर्थः। पुनरपि अवस्थान असामर्थ्ये कारणम् आह निमित्तानि च सूचकतया आसन् अदुःखस्य विपरीतानि वामनेत्रस्फुरणादीनि पश्यामि अनुभवामि। अतः अपि नावस्थातुं शक्नोमि इत्यर्थः। अहम् अनात्मवित्वेन दुःखित्वात् शोकनिबन्धनं क्लेशम् अनुभवामि। त्वन्तु सदानन्दरूपत्वात् शोकासंसर्गीति कृष्णपदेन सूचितम्। अतः स्वजनदर्शने तुल्येऽपि शोकासंसर्गित्वलक्षणादिविशेषत्वं माम् अशोकं कुरु इति भावः। केशवपदेन च तत्करणसामर्थ्यम्। को ब्रह्मा सृष्टिकर्ता ईशो रुद्रः संवर्ता तौ वात्यनुकम्प्यतया गच्छति इति तद्व्युत्पत्तेः। भक्तदुःखकर्षित्वं वा कृष्णापदेनोक्तम्। निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे। केशवपदेन च केश्यादि दुष्टदैत्यनिबर्हणेन सर्वदा भक्तान् पालयसीत्यतो मामपि शोकनिवारणेन पालयिष्यसि इति सूचितम्। एवं लिङ्गद्वारेण समीचीनप्रवृत्तिहेतुभूतत्वज्ञानप्रतिबन्धकीभूतं शोकम् उक्त्वा सम्प्रति तत्कारितां विपरीतप्रवृत्तिहेतुभूतां विपरीतबुद्धिं दर्शयति। श्रेयः पुरुषार्थः दृष्टम् अदृष्टं वा बहुविचारणाद् अनुपश्यादपि न पश्यामि।
अस्वजनम् अपि युद्धे हत्वा श्रेयो न पश्यामि। द्वाविमौ पुरुषौ लोके सूर्यमण्डलमेदिनौ परिव्राग्योगयुक्तश्चरणे चाभिमुखो हतः इत्यादिना हतस्यैव श्रेयो विशेषाभिधानात् धन्तुस्तु न किञ्चित् सुकृतम्। एवमस्वजनवधेऽपि श्रेयसो भावे स्वजनवधे सुतरां तद् अभाव इति जापयितुं स्वजनम् इति उक्तम्। एवम् अनाहववधे श्रेयो न अस्ति इति सिद्धसाधनवारणाय आहव इति उक्तम्। येषाम् अर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च त इमेव स्थिता युद्धे प्राणांस् त्यक्त्वा धनानि च। प्राणधनशब्दौ तु तद् आशालक्षकौ। स्वप्राणत्यागे अपि स्वबन्धूनाम् उपभोगाय धनाशा सम्भवेद् इति तद्वारणाय पृथक् धनग्रहणम्। आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः स्यालाः सम्बन्धिनस्तथा। येषाम् अर्थे राज्याद्यपेक्षितं ते अत्र नागता इति आशङ्क्य तान् विशिनष्टि स्पष्टम्। ननु यदि कृपया त्वम् एतान् न हंसि तर्हि त्वाम् एते राज्यलोभेन हनिष्यन्ति एव। अतस्त्वमेव एतान् हत्वा राज्यं भुङ्क्षेत्यत आह। त्रैलोक्यराज्यस्य अपि हेतोः तत्प्राप्त्यर्थम् अपि अस्मान् घ्नतः अपि एतान् न हन्तुमिच्छामि। इच्छामि अपि न कुर्याम् अहम्। किं पुनर्हन्याम् महीमात्रम् प्राप्तये तु न हन्यामिति किमु वक्तव्यम् इति अर्थः। मधुसूदन इति सम्बोधयन् वैदिकमार्गप्रवर्तकत्वं भगवतः सूचयति। एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन्न मही कृते। नन्वन्यान् विहाय धार्तराष्ट्रा एव हन्तव्याः तेषाम् अत्यन्तक्रूरतर तद्दुःखदातॄणां वधे प्रीतिसम्भवादित्यतः धार्तराष्ट्रान् दुर्योधनादीन् भ्रातॄन् निहत्य स्थितनामस्माकं का प्रीतिः स्यात् न का पीत्यर्थः। न हि मूढजनोचित क्षणमात्रवर्ति सुखाभासलोभेन चिरतर नरक यातना हेतुर्बन्धुवधोऽस्माकं युक्त इति भावः। जनार्दन इति सम्बोधनेन यदि वध्या एते तर्हि त्वमेव एतान् जहि प्रलये सर्वजनाहिंसकत्वे अपि सर्वपापासंसर्गित्वाद् इति सूचयति। ननु अग्निदो गरदश्चैव शस्त्रपाणिर्धनापाहः क्षेत्रदारहरश्चैव षडेते ह्याततायिनः इति स्मृतिरेतेषां च सर्वप्रकारैराततायित्वात् आततायिनमायान्तं हन्याद् एव विचारवन्। न आततायिवधे दोषो हन्तुर्भवति कश्चन इति वचनेन दोषाभावप्रतीतेर्हन्तव्या एव। दुर्योधनादय आततायिन इति आशङ्क्य आह पापम् एव इति। एतान् आततायिनः अपि हत्वा स्थितान् अस्मान् पापम् आश्रयेद् एव इति सम्बन्धः। अथवा पापम् एव आश्रयेन्
न किञ्चिद् अन्यद्दृष्टदृष्टं वा प्रयोजनम् इति अर्थः। न हिंस्यात् इति धर्मशास्त्रात् आततायिनं हन्यात् इति अर्थशास्त्रस्य दुर्बलत्वात्। तदुक्तं याज्ञवल्क्येन। स्मृत्योर्विरोधे न्यायस्तु बलवान् व्यवहारतः, अर्थशास्त्रात्तु बलवद्धर्मशास्त्रम् इति स्थितिः इति। अपरा व्याख्या। ननु धार्त्राराष्ट्रान् घ्नतां भवतां प्रीत्यभावे अपि युष्मान् घ्नतां धार्तराष्ट्राणां प्रीतिरस्त्येवातस्ते युष्मान् हन्युरित्यत आह पापम् एव इति। अस्मान् हत्वा स्थितान् एतान् आततायिनो धार्तराष्ट्रान् पूर्वमपि पापिनः साम्प्रतम् अपि पापम् एव आश्रयेन् नान्यत् किञ्चित् सुखम् इत्यर्थः। तथा च आयुध्यतोः अस्मान् हत्वा एत एव पापिनो भविष्यन्ति, न अस्माकं कापि क्षतिः पापासम्बन्धादि इति प्रत्ययः इति अभिप्रायः। निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन, पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः। फलाभावाद् अनर्थसम्भवाच्च परहिंसा न कर्तव्येति न च श्रेयः अनुपश्यामि इति आरभ्य उक्तं तद् उपसंहरति। अदृष्टफलाभावः अनर्थसम्भवश्च तच्छब्देन परामृश्यते। दृष्टसुखाभावम् आह स्वजनं हि इति। माधव इति लक्ष्मीपतित्वान्न अलक्ष्मीके कर्मणि प्रवर्तयितुम् अर्हसि इति भावः। तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान्। बाय। स्वजनं हि कथं हत्वा सुखिनः स्याम माधव। कथं तर्हि परेषां कुलक्षये स्वजनहिंसायां च प्रवृत्तिः तत्र आह। लोभ उपहत बुद्धित्वात् तेषां कुलक्षयादि निमित्त दोष प्रतिसन्धान अभावात् प्रवृत्तिः संभवति इत्यर्थः। अतएव भीष्मादीनां शिष्टानां बन्धुवधे प्रवृत्तत्वात् शिष्टाचारत्वेन वेदमूलत्वादितरेषामपि प्रवृत्तिः उचित इति उपास्तम। हेतुदर्शनाच्च इति न्यायात्। तत्र हि लोभादिहेतुदर्शने वेदमूलत्वं न कल्प्यत इति स्थापितं। यद्यप्येते न पश्यन्ति तथापि कथम् अस्माभिर्न ज्ञेयम् इति उत्तरश्लोकेन सम्बन्धः। यद्यप्येते न पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम्। ननु यद्यप्येते लोभात् प्रवृत्ताः तथापि आहूतो न निवर्तेत द्यूतादपि रणदपि इति विजितं। क्षत्रियस्य इत्यादिभिः क्षत्रियस्य युद्धं धर्मो युद्धार्जितं च धर्म्यं धनमिति शास्त्रे निश्चयाद्भवतां च तैः आहूतत्वाद्युद्धे प्रवृत्तिरुचितैवेत्याशङ्क्याः। अस्मात् पापाद् बन्धुवद फलकयुद्धरूपात् अयम् अर्थः। श्रेयः साधनताज्ञानं हि प्रवर्तकं श्रेयश्च तद्यज्यश्रेयो न अनुबन्धि। अन्यथा श्येनादीनामपि धर्मत्वापत्तेः। तथा च उक्तं फलतः अपि च यत्कर्म न अनर्थेन अनुबध्यते केवल प्रीतिहेतुत्वात् तद्धर्मम् इति कथ्यते इति। ततश्चाश्रेयोनुबन्धितया शास्त्र प्रतिपादिते अपि श्येनादौ एवास्मिन् युद्धेऽपि न अस्माकं प्रवृत्तिः उचित इति।
कथं न ज्ञेयम् अस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन। एवं च विजयादीनाम् अश्रेयस्त्वेन अनाकाङ्क्षितत्वान् न तदर्थं प्रवृत्तिर्तव्यम् इति दृढयितुम् अनर्थानुबन्धित्वेन आश्रयेस्त्वमेव प्रपञ्चयन्नाह। सनातनाः परम्पराप्राप्ताः कुलधर्माः कुलोचिता धर्माः कुलक्षये प्रणश्यन्ति कर्तुरभावात् उत अपि अग्निहोत्रादि अनुष्ठातृपुरुषनाशेन धर्मे नष्टे। जात्यभिप्रायम् एकवचनम् अवशिष्टं बालादिरूपं कृत्स्नमपि कुलधर्मः अभिभवति स्वाधीनतया व्याप्नोति। उत शब्दः कृत्स्नपदेन सम्बध्यते। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत। अस्मदीयैः पतिभिः धर्मतिक्रम्य कुलक्षयः कृतश्चेदस्माभिरपि व्यभिचारे कृते को दोषः स्याद् इति एवं कुतर्काः हताः कुलस्त्रियः प्रदुष्येयुः इति अर्थः। अथवा कुलक्षयकारि पतित-पति-सम्बन्धादेव स्त्रीणां दुष्टत्वम् आशुद्धेः सम्प्रतीक्षो हि महापातकदूषितः इत्यादि स्मृतेः। अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः। कुलस्य संकरश्च कुलघ्नानां नरकायैव भवति इति अन्वयः। न केवलं कुलघ्नानाम् एव नरकपातः किन्तु तत्पितॄणाम् अपि इति आह पतन्ति इति। हि शब्दः अपि अर्थे हेतौ वा पुत्रादीनां कर्तॄणाम् अभावाल्लुप्ता पिण्डस्य उदकस्य च क्रियात् येषां ते तथा कुलघ्नानां पितरः पतन्ति नरकाय एव इति अनुषङ्गः। संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः। जातिधर्माः क्षत्रियत्वादि निबन्धनाः कुलधर्मा असाधारणाश्च एतैः दोषैः उत्साद्यन्ते उत्सन्नाः क्रियन्ते विनाश्यन्त इति अर्थः। दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः। ततश्च प्रेतत्वपरावृत्तिकारणाभावान् नरके एव केवलं निरन्तरं वासो भवति ध्रुवम् इति अनुशुश्रुम इति आचार्याणां मुखाद्वयं श्रुतवन्तो न स्वाभ्यूहेन कल्पयाम इति पूर्वोक्तस्यैव दृढीकरणम्। उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम। बन्धुवधपर्यवसायी युद्धाध्यवसायोऽपि सर्वथा पापिष्टतरः किं पुनर्युद्धम् इति वक्तुं तद् अध्यवसायेन आत्मानं शोचन् आह। यदि दृशीते बुद्धिः कुतस्तर्हि युद्धभिनिवेशेन आगतः असि इति न वक्तव्यम्। अविमृश्यकारितया मयौद्धत्यस्य कृतत्वादिति भावः। अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः। ननु तव वैराग्ये अपि भीमसेनादीनां युद्धोत्सुकत्वाद् बन्धुवधो भविष्यति एव त्वया पुनः किं विधेयम् इति अत आह। प्राणादपि प्रकृष्टो धर्मः
प्राणभृताम् अहिंसा पापानिष्पत्तेः तस्माज्जीवनापेक्षया मरणम् एव मम क्षेमतरम् अत्यन्तं हितं भवेत्। प्रियतरम् इति पाठे अपि स एव अर्थः। अप्रतीकारं स्वप्राणत्राणाय व्यापारम् अकुर्वाणं बन्धुवधाध्यवसायं मात्रेणापि प्रायश्चित्तान्तरहितं वा। तथा च प्राणान्त प्रायश्चित्तेनैव भविष्यति इति अर्थः। यदि माम् अप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत्। यदि माम् अप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत्। संजय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः। ततः किं वृत्तम् इति अपेक्षायां सङ्ख्ये सङ्ग्रामे रथोपस्थे रथस्य उपविशेषः पूर्वं युद्धार्थम् अवलोकनार्थं च उत्थितः सन् शोकेन संविघ्नं पीडितं मानसं यस्य सः इति श्रीमत्परमहंस परिव्राजकाचार्य विश्वेश्वर सरस्वती पादशिष्य सूनु मधुसूदन सरस्वती विरचितायां श्रीमद्भगवद्गीता गूढार्थदीपिकायां प्रथमोऽध्यायः।